श्रीगुरुभ्यो नमः। ओम श्रीमात्रे नमः। श्रीमातंगी सुमुखी कवचम्। श्रीपार्वत्युवाच देवदेव महादेव सृष्टिसंहारकारक मातंग्याः कवचं ब्रूहि यदि स्नेहोऽस्ति ते मयि। शिव उवाच अत्यन्तगोपनं गुह्यं कवचं सर्वकामदं तव प्रीत्या मया ख्यातं नान्येष कथ्यते शुभे। शपथं कुरु मे देवी यदि किञ्चित् प्रकाशसे अनया सदृशी विद्या न भूता न भविष्यति। ध्यानं शवासनां रक्तवस्त्रां युवतीं सर्वसिद्धिदाम् एवं ध्यात्वा महादेवीं पठेत् कवचमुत्तमम्। उच्छिष्टं रक्षतु शिरः शिखां चण्डालिनी ततः सुमुखी कवचं रक्षेत् देवी रक्षत चक्षुषी। महापिशाचिनी पायात् नासिकां ह्रीं सदावतु ठः पातु कण्ठदेशं मे ठः पातु हृदयं तथा ठो भुजौ बाहुमूले च सदा रक्षतु चण्डिका। ऐं च रक्षतु पादौ मे सौः कुक्षिं सर्वतः शिवा। ऐं ह्रीं कटिदेशं च आं ह्रीं सन्दिषु सर्वदा। ज्येष्ठमातङ्ग्यङ्गुलीर्मे अङ्गुल्यग्रे नमामि च। उच्छिष्टचण्डालिमां पातु त्रैलोक्यस्य वशङ्करी। शिवे स्वहा शरीरं मे सर्वसौभाग्यदायिनी। उच्छिष्टचण्डालिमातङ्गी सर्ववशङ्करि नमः। स्वाहा स्तनद्वयं पातु सर्वशत्रुविनाशिनी। अत्यन्तगोपनं देवी देवैरपि सुदुर्लभम्। भ्रष्टेभ्यः साधकेभ्योऽपि द्रष्टव्यं न कदाचन। दत्तेन सिद्धिहानि स्यात् सर्वथा न प्रकाश्यताम्। उच्छिष्टेन बलिं दत्त्वा शनौ वा मङ्गले निशि रजस्वलाभगं स्पृष्ट्वा जपेन्मन्त्रं च साधकः। रजस्वलाया वस्त्रेण होमं कुर्यात् सदा सुधीः। सिद्धविद्या इतो नास्ति नियमो नास्ति कश्चन। 8सहस्रं जपेन्मन्त्रं दशांशं हवनादिकं भूर्जपत्रे लिखित्वा च रक्तसूत्रेण वेष्टयेत्। प्राणप्रतिष्ठामन्त्रेण जीवन्यासं समाचरेत्। स्वर्णमध्ये तु संस्थाप्य धारयेत् दक्षिणे करे। सर्वसिद्धिर्भवेत् तस्य अचिरात् पुत्रवान् भवेत्। स्त्रीभिर्वामकरे धार्यं बहुपुत्रा भवेत् तदा। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च साङ्गना। जीवत्वत्सा भवेत् सापि समृद्धिर्भवति ध्रुवम्। शक्तिपूजां सदा कुर्यात् शिवा बलिं प्रदापयेत्। इदं कवचमज्ञात्वा मातङ्गी यो जपेत् सदा तस्य सिद्धिर्न भवति पुरश्चरणलक्षतः। इति श्री रुद्रयामलतन्त्रे श्रीमातङ्गी सुमुखी कवचम्।